बिल्वपत्राणि त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखे बिल्वपत्रेश्च यच्छिद्रे कोमले शुभे शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डे बिल्वपत्रेश्च पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो एकबिल्वं शिवार्पणं शालिग्रामशिलामेकां विप्राय जातु अर्पयेत् सोमयज्ञमहापुण्यम् एकबिल्वं शिवार्पणं दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानम् एकबिल्वं शिवार्पणं लक्ष्म्यास्तन उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणं तुलसी बिल्व निर्गुण्डी जम्बीरामलकं तथा पंचबिल्वम् इति ख्यातम् एकबिल्वं शिवार्पणम् एकबिल्वपत्रेण शिवलिङ्गार्चनं कृतं त्रैलोक्यं तस्य वंश्यं च भवेत् नास्य यत्र संशयः।